अनन्तसंसारसमुद्रतारा नौकायिताव्यां गुरुभक्तिताभ्यां वैराग्यसाम्राजः पूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां कवित्ववाराशिनिशाङ्गराभ्यां दौर्भाग्यदावाम्बुदमालिकाभ्यां दूरीकृतानं रविपातिताभ्यां नमो नमः श्रीगुरुपादुकाभ्यां तदाययो श्रीपतितां समीयो कदाचिदप्याशु दरिद्रवर्य मूकाश्च वाचस्पतितां हिताभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नालीकनिकाशपदाकृताभ्यां नानाविमोहादिनिवारिकाभ्यां नमः जनाभीष्टप्रदाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां पालिमौलिव्रजरत्नकान्ति सरिद्विराज चषकन्यकाभ्यां नृपद्वदाभ्यां नतलोकपन्तेः नमो नमः श्रीगुरुपादुकाभ्यां आपान्हकारार्कपरं पराभ्यां तापात्र्याहीन्द्रखगेश्वराभ्यां जयद्विसक्षु क्षदवानवाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां समाधिषट्कप्रदवैभवाभ्यां समाधिदानव्रतदीक्षिताभ्यां प्रमादवाङ्घ्रिस्थिरभक्तिकाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां स्वार्चापराणामखिलेष्टताभ्यां स्वाहा सहायाक्षदुरन्तराभ्यां स्वान्ताज भावा पदपूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां कामादिसर्पा व्रजगारुदाभ्यां विवेकवैराग्यनिधि प्रदाभ्यां बोधप्रदाभ्यां मृतमोक्षताभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् अनन्तसंसारसमुद्रतारा नौकायिताभ्यां गुरुभक्तिताभ्यां वैराग्यसाम्राजनपूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां कवित्ववाराशिनिशाङ्गराभ्यां दौर्भाग्यदावाम्बुदमालिकाभ्यां दूरीकृतानां रविपातिताभ्यां नमो नमः श्रीगुरुपादुकाभ्यां तथाययो श्रीपतितां समीयो कदाचिदप्याशु दरिद्रवर्य मूकाश्च वाचस्पतितां हिताभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नीकनिकाशपदाकृताभ्यां नानाविमोहादिनिवारिकाभ्यां नमः जनाभीष्टप्रदाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां बालिमौलिव्रजरत्नकान्ति सरिद्विराज झषकन्यकाभ्यां
Nृपद्वदाभ्यां नतलोकपथे नमो नमः श्रीगुरुपादुकाभ्याम् आपान्धकारार्कपराभ्यां तापत्रयाहीन्द्रखगेश्वराभ्यां जयातिसंशोषणवाटवाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् समाधिषट्कप्रदवैभवाभ्याम् समाधिदानव्रतदीक्षिताभ्याम् रमानवाङ्घ्रे स्थिरभक्तिताभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् स्वच्छपराणामखिलेष्टताभ्यां स्वाहा सहायाक्षदुरन्तराभ्यां स्वान्ता च भावा प्रदपूर्जनाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् कामादिसर्प व्रजगारुडाभ्यां विवेकवैराग्यनिधि व्रताभ्यां मोक्षप्रदाभ्यां कृतमोक्षताभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् अनन्तसंसारसमुद्रतार नौकायिताभ्यां गुरुभक्तिताभ्यां वैराग्यसाम्राज्यपूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् कवित्ववाराशिनिशाङ्गराभ्यां दौर्भाग्यदावाङ्मुदमालिकाभ्यां दूरीकृतानां रविपात्रिताभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् तथाययो श्रीपतितां समीयो कदाचिदप्याशु नरेन्द्रवर्य मूकाश्च वाचस्पतितां हिताभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् कालीकनिकाशपदा हृदाभ्यां नानाविमोहादिनिवारिकाभ्यां नमाजनाभीष्टतती प्रथाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् वालिमौली व्रजरत्नकान्ति सरिद्विराजकन्यकाभ्यां नृपध्वनाभ्यां नतलोकपद्मेः नमो नमः श्रीगुरुपादुकाभ्याम् आपान्धकाराभ्यां तापत्रयाहीन्द्रखगेश्वराभ्यां जयातिसंशोषणवाडवाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् समाधिषट्कप्रदवैभवाभ्यां समाधिदानव्रतदीक्षिताभ्यां रमानवाङ्घ्रे स्थिरभक्तिताभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् स्वाच्छापराणामखिलेष्टताभ्यां स्वाहा सहायाक्षदुरन्तराभ्यां स्वान्ता च भावा प्रदपूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् कामादिसर्प व्रजगारुडाभ्यां विवेकवैराग्यनिधि प्रदाभ्यां बोधप्रदाभ्यां कृतमोक्षताभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नमो नमः
श्री